वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि समाभृताः आवमाने स्वस्त्ययनेः सुदुघाहि घृतस्तुतः ऋषभिः संभृतोरसः ब्राह्मणे सुमृतकमहितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां राजावत्यं पवित्रं सदाद्यामगमहिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनेमहे इन्द्रस्तनेते सहमा पुनादो सोमस्वस्त्या वरुणस्वमीक्ष्या यमो राजा प्रमणाभिः पुनादमा यादवेदमोर्जयञ्जा पुनादो भोर्भुवस्वः दक्षञ्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तद्विपदे संचतुष्पदे ॐ शान्ति शान्ति शान्ति।
तदा चनस्तरेराशिनेन्द्रादस्य च दाशुषे उपोपेन्नमागवन् भोजयन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा तदा चनप्रयच्छस्वपे निपाच जन्मानि सुरेयादित्यसवानन्दयन्द्रियमातस्ता अमृतं दिव्या आदित्येभ्यस्त्वा यज्ञो देवानां प्रत्येदिशं नमादित्यासो भवता प्रलयन्ताः आवोर्वाचे समधर्वा विद्यादग्गोच्चद्यावारिवो वित्तरादादित्येभ्यस्त्वा शिवस्वा आदित्यैषते सोमपेतस्तस्मिन्मत्स्वा तदस्मै नरो वजते तदा तनयदा आदिर्दादम्बाते वापमश्रुतः पुमान्पुत्रो जायते विन्दते वस्वदा विश्वाहारपजयते गृहे वाममञ्जता वितर्वाममत्वा दिवे देवे वाममत्तं व्यग्रतावेः वामस्तहिक्षयत्तदेव भूरया धिया वामभाजस्यामा अयामरेः दोदता वित्रोजनोधाक्षणमये देहे जन्वायज्ञं जन्वायज्ञपादं पगायत वित्रत्वा पयामरेः दोदशर्मादप्रदष्टानो मृगदक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एष तेजो नर्विश्वेभ्यस्त्वा देवेभ्यः पयामरेः दोति बृहस्पते सुदस्यते देवतोमा इन्द्रायन्द्रियावतपत्ने एवतो ग्रह अवरुध्यासम् अहं परस्तादकमवस्थाद्यदन्तरिक्षं ततो मे पिता अहग्सूर्यां भजतो तदर्शाहं देवानां परमं गुहायते अग्ने वाक्पत्ने सजोर्देवेन त्वष्ट्रा सोमं विपस्वाः प्रजापातर्विषा आधिरेतो धारेतो मये देहे प्रजापातेस्ते वृष्णो रेतो दशो रेतो धामासीया पयामरेतो हरिरधिहारिरो जना हरिभ्यान्त्वा हर्य अध्यानास्ता सकसो मायिन्द्राय यस्ते देवसोमा सुशरर्भक्षो योगोदनेः तस्यादयिष्ठया जडत्तुदस्थो मत्सदक्तास्तस्योपाहूत उपाहूतस्य भक्षयामि इक्ष्वाहि केचिना हरे वृषाणा कक्षप्रा अता आनयन्द्रसोमपागिरामुपश्रुतिञ्जरा पयामरेः तोषेन्द्रा आयत्वादोलचिना एष तेजो निरिन्द्रा आयत्वादोलचिने आदिष्टवृत्रहण्डतं यत्ता ते ब्रह्माणा हरे अर्वाचेन गते मनोग्रावा गुणोतु वग्धुना पयामरेः तोषेन्द्रा आयत्वादोलचिना एष तेजो निरिन्द्रा आयत्वादोलचिने इन्द्रमन्धरे एव हतो प्रायतिष्ठतवथम् ऋषेणाञ्जत्तदेरपायज्ञं च मानुषाणां पयामरेः तोषेन्द्रा आयत्वादोलचिना एष तेजो निरिन्द्रा आयत्वादोलचिने यस्मान्न जातः परो अन्योऽस्ति य आविवेद भुवानानि विश्वा प्रजापातिप्रदया सग्गररानस्त्रेण ज्योतिर्गरते तथोऽलसि इन्द्रस्तसम्राड्वरोरस्य राजतौ ते भक्षं जग्गदुरग्रहेदं तयोरगमनो भक्षं भक्षयामि वाग्देवी जोषानाथोमस्य द्रुपदजगप्राणेन स्वाहा अग्नायोग्गरिपवता सुवोर्जमिषं जनः आरेभादुच्छुनाम् पयामरेः तोऽस्यग्नय अत्वा वर्तते एष तेजो निरग्नय अत्वा वर्तते अग्ने वर्चस्वन्वर्चस्वाग्रस्तं देवेष्वसि वर्चस्वानहं मानुष्येषभूयासम् अग्ने पवस्वस्मै वर्चस्सु वीर्यं तदध्रजं मयपोषं पयामरेः तोऽस्यग्नय अत्वा वर्चत एष तेजो निरग्नय अत्वा वर्चते अग्ने वर्चस्वन्वर्चस्वाग्रस्तं देवेष्वसि वर्चस्वानहं मानुष्येषभूयासम् उत्तिष्ठन्नो जगपीत्ते सुप्रे अवेपयः सोमामिन्द्रतमोषितं पयामरेः तोषेन्द्र आयत्तौ जात एष तेजो निरिन्द्र आयत्तौ जाते इन्द्र ओजस्वन्नोजस्वाग्रस्तं देवेष्वसि ओजस्वानहं मानुष्येषभूयासम् अदृश्रमस्य केतवो विरस्मयो जनाौ अनो राजन्तो अग्नजो ओजत पयामरेः तोजसूर्यायत्वा भ्राज एष तेजो नः सूर्यायत्वा भ्राजे सूर्यभ्राजस्वन्भ्राजस्वाग्रस्तं देवे
देवेश्वसि भ्राजस्त्वरहं मानुष्येषभूजासम् उदत्यं जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यं पयामृतोज सूर्याय त्वां भ्राजयेष तेजो नः सूर्याय त्वां भ्राजे सूर्यभ्राजस्तन्भ्राजस्त्वागस्तं देवेश्वसि भ्राजस्त्वानहं मानुष्येषभूजासम् चित्रं देवानामुदाकादनेकं चक्षुर्मित्रस्य वरो न स्याग्नेः आप्राद्यावः पृथिवी अन्तरिक्षग्रसूर्यः आत्मा जगतस्तस्तुषश्च पयामृहितोज सूर्याय त्वां भ्राजयेष तेजो नः सूर्याय त्वां भ्राजे सूर्यभ्राजस्तन्भ्राजस्तागस्तं देवेश्वसि भ्राजस्त्वानहं मानुष्येषभूजासम् विनायन्द्रमृधो जगनीता यत्सप्रतन्यतः योऽस्माउ आविदासत्तदारङ्गमजातमाः पयामृहितोऽसीन्द्रायत्वा विमृधा एष तेजो निरिन्द्रायत्वा विमृध वाचस्पतिं विश्वकर्माणमोदय मनोजिवं वाच अद्याहुवेमां तनो विश्वानि हवानानि जोषद्विश्वसम्भोरवादे साधुकर्माम् पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मण्यभिषा वावृधानस्त्वयं याजत्व पृथिवीमुतज्जाम् मुख्यन्तन्याभिधः सपत्नाजिहास्माकं मघवा सूरिरस्तो पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मण्यभिषावर्धानेन त्राता रवीन्द्रामकर्णोरजिद्यं तस्मै वितः समानमन्तपूर्वे रजमुग्रो विकव्यो यथा तत् पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे पयामृहितोऽस्यग्नयत्वा गायत्रच्छन्दसङ्गृह्णामीन्द्रायत्वा दृष्टच्छन्दसङ्गृह्णामि विश्वेभ्यस्ता देवेभ्यो जगच्छन्दसङ्गृह्णाम्यो नट्टप्ते विघरः प्रेसेनान्तापत्पन्नाधो नामिककोणनानान्तापत्पन्नाधो नामिबन्धनानान्तापत्पन्नाधो नामिमध्वन्तमानान्तापत्पन्नाधो नामि शुक्रन्ता शुक्राधो नाम्यन्नो रूपे सूर्यश्च रश्मिषु ककुहग्रूपं रेषभस्य रोचते मृगस्तोमस्सोमस्य पुरोगाः शुक्रः शुक्रस्य पुरोगाः यत्ते सोमादाभ्यं नाम जाग्रेभि तस्मै त्वा गृह्णामि तस्मै ते सोमसोमाय स्वाहा उषिक्तं देव सोमाग्ने प्रियं पातोपेः वसेत्तं देव सोमेन्द्रस्य प्रियं पातोपेः अस्मत्साखात्वं देवतोमविश्वेषां देवानां प्रियं पातोपेः प्राणायामे वर्चोदा वर्चते पवस्व व्यानायामे वर्चोदा वर्चते पवस्व उदानायामे वर्चोदा वर्चते पवस्व वाचे मे वर्चोदा वर्चते पवस्व ततो दक्षाभ्यां मे वर्चोदा वर्चते पवस्व श्रोत्राय मे वर्चोदा वर्चते पवस्व चक्षुर्भ्यां मे वर्चोदथो वर्चते पवेथाम् आत्मने मे वर्चोदा वर्चते पवस्सौजासे मे वर्चोदा वर्चते पवस्वायुषे मे वर्चोदा वर्चते पवस्व विश्वाभ्यो मे प्रजाभ्यो वर्चोदथो वर्चते पवेथाम् कोऽसि कतमोऽसि कस्य आसि को नामा आसि यस्याते नामामन्मह्यन्ता सोमेनाते दृपामां भूर्भुवस्सस्य प्रजा प्रजया भूयासम् सुवीरो वीरैः सपोषः पोषैः उदत्यं जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यं चित्रं देवानामुदागादनेकं चक्षुर्मित्रस्य वरो न स्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षग्रसूर्य आत्मा जगतस्तस्तुषश्च अग्नेन या सुपथा राजे अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्पञ्चो हरानमेन भोजष्टान्तेन मा भुक्तिं विधेम अजन्नो अग्निर्वरेवत्कणोत्वयं मृधः पुरयेत प्रबिन्दन् अयं वाजा अञ्जयतु वाजा दाता अयज्ञसत्रो अञ्जयदजरगेषानः स्वाहा रूपेण वो रूपमभ्यागां ततो वो विश्ववेदा विभाजतो ततस्यापथा प्रेता चन्द्रदक्षिणाः
विश्वपश्यव्यन्तरिक्षं यदस्वतदश्चैः ब्राह्मणमध्यवेदेय पितृमन्दं पैतृमध्यमशेमाश्रयजग्गसुधातो दक्षिणम् अस्मन्द्रातादेवत्रागच्छ प्रदाता रमावीश अग्नय अत्वामख्यं वरुणो ददातु सोमदत्तमस्यात् आयुर्दात्रये धिमयो मख्यं प्रतिग्रहेत्रे रुद्रायत्वामख्यं वरुणो ददातु सोमदत्तमस्यात् प्राणो दात्रये धिमयो मख्यं प्रतिग्रहेत्रे प्रगत्पदाय त्वामख्यं वरुणो ददातु सोमदत्तमस्यात् त्वद्दात्रये धिमयो मख्यं प्रतिग्रहेत्रे यमाय त्वामख्यं वरुणो ददातु सोमदत्तमस्यात् अयो दात्रये धिमयो मख्यं प्रतिग्रहेत्रे को दात्कस्मादात् कामो दात्कामायादात् कामो दाता कामप्रतिग्रहीता कामहितत्ते तपा काम सदा वो न जामहे तमिन्द्रनो मनादाने जगोभिः सग्ग सूर्यभिर्मघवान् सग्ग स्वस्त्या सम्ब्रह्मणा देवगतं यदत्यसं देवानाग्रसुपतौ यज्ञयानां संवत्सरपयसा सन्तरोभिरगन्महिमनासा सग्ग शिवेन त्वष्टा सुदत्रो विदधातु राजो नो माष्टुतन्वो यद्विलिष्टम् धातारादिस्साभितयदञ्जोषन्तां प्रजापादर्निधिपा देवो अग्निः त्वष्टा विष्णुं प्रजया आसग्गररानो यजमानाय द्रवीणं ददातु सुगावो देवाः सदाना अकर्मज आजग्मेदग्गसवानं जुषानाः भरामाना वहामाना हवेग्यश्चस्मे दत्तवसवो वसूनि या आवाहवसतो देवदेवाग्गस्तां प्रेरायस्वे अग्न्यसदस्ते यक्षिवाग्गसप्पपिवाग्गसश्च विश्वेशं घर्मङ्गस्वरातिष्ठतानो भयग्रहित्वा अप्रयत यज्ञ अस्मिन्नग्ने होतारवव्रेणे महीह वृधागया हृदागुदादमिष्टा प्रजानन्यज्ञमुपायाहि विद्वान् देवागातविदो गातमित्वा गातमिद मनादस्पद इमं देव यज्ञस्वाहा वातेदाः यज्ञा यज्ञं गच्छ यज्ञपातिं गच्छ स्वांयोनिं गच्छ स्वाहा एष ते यज्ञो यज्ञपते सगतोक्तवागः सर्वावीरस्तञ्जोडस्य स्वाहा माहेभ्योर्मावृदागः उरुग्रहिराज वरोणश्चकार सूर्याय पन्थामन्वे तवाउ अपदे पादा प्रतिधातवे करुतापा भक्ता हृदया विदश्चित् समुद्रे देहतां सन्दस्सन्द्वाविषन्तोषदेरुतापाः यज्ञस्य त्वा यज्ञपदे सोक्तोक्तौ नमो वाके वेदेमयत्स्वाहा देवी रापयेषवो गर्भस्तग्ग सुप्रेतग्ग सुभृतं विभृता देवासो महिषते लोकपरे च वक्षि सञ्चावक्षि अवावृतनजं पुरनचरुराचनजं पुनः अवादेवेद्देवकृतमेनो याचमपमर्तैरमत्यागतं पुरुराप्नो देवर्षस्वाहे देवानाग्रसमिदासि एजासदधामास्य गर्भो जराजोनाथः यथायं वायुरेजासि यथा समुद्र एजत्ते वायं दधामास्य अस्रज्जराजोनाथः यस्यास्ते यज्ञयो गर्भो यस्यायोनिर्हिरण्यये अंगान्यक्रोधायश्च तम् मात्रा समाजेतमङ्गस्वाहा पुरुदस्मो विशोरोपयन्दोरं धर्मा हिमानामानञ्जदेराः
एकापतेयं द्विपदे इन्द्रपदें चतुष्पदेमट्टापातेयं भुवनानप्रदन्ताग्स्वाहा मरुतो यश्च यक्षये पाथादिवो वेमगतः रसो गोपातमोजनाः महीद्यौ प्रेतवेदान इमं यज्ञं मे मक्षताम् वृदान्नो परे एमभिः आजिग्रकलशं मक्यात्वा आविसन्तिन्दावः पुनारोज्जानवत्तस्थानसहस्रं दक्षरुदारापयस्वते पुनर्मावेशताद्रयिः अव्येकान्यलेरन्ते चन्द्रज्योतिते तरस्वते महिविश्रोति एताते अग्ने नामान् देवेषो वासुगतं ब्रूतात् इहरतेरिहरामध्यमिहदतेरिकस्वधृति स्वाहा उपसजं धर्मं मात्रे धरणो मातरन्धयन् राजस्पोषामस्मासोऽधिधरत् स्वाहा अगन्मज्योतिरमत अभोमदिवं पृथिव्या अद्यारुहाम अभिधामदेवान् स्वर्ज्योतिः युवन्तमिन्द्रापर्वता पुरो युधायो न पृतन्यातपतन्तमिद्धातं वज्रे धर्मादरश्रेष्ठविश्वताः भूर्भुवः प्रजा प्रजया भूजासं सुविशो वीरैश्चपोषपोषैः परमेष्टभिधेद प्रजापातवाचव्याहृतायाबन्धो अच्छेदस्य पिता तन्याम् विश्वकर्मादीक्षायां पूषासो मक्रयण्याम् इन्द्रस्य मरुतश्च क्रयायोपोत्थितः असुरपण्यमानो मित्रक्रीतः विष्टुस्यपिष्ट ऊरा आसन्नो विष्टुर्नरन्देश प्रोक्यमानः सोमागतो वरुण आसन्द्यामासन्नः अग्निराग्नेद्रयन्द्रो अविर्धाने अथर्वोपावह्यमानो विश्वे देवा अग्रशुर्नप्यमानेषु विष्णोराप्रेतपा अप्यायमानो यमः सूयमानो विष्णुः सम्भ्रियमानः वायुः पूजमानः शुक्रपूतः शुक्रक्षेरक्षेर्मन्त्रे सक्तस्येः विश्वे देवाच्छामथेषोन्निहितोऽसुरो मायोद्यातः रुद्रो हुजमानो वातोऽभ्यावृत्तो न चक्षा प्रतिज्ञातो भक्षपीतपितरो नारासक्तः साध्यमानः सिन्धोरवभृतायोध्यातः समुद्रो अभ्यवह्यमानः सलिलप्लप्लुतः रजोरोजसास्कभिता रजा अग्रसिवीर्यभिर्वीरता माधविष्टा यावत् अप्राहीतातगोभिर्विष्णो अकन्वरो न पूर्वहोतौ देवान् दिवामगण्यग्रस्ततो माद्रवेणमष्टमनुष्या आनन्तरिक्षमगण्यग्रस्ततो माद्रवेणमष्टो पितॄन् पृथिवीमागण्यग्रस्ततो माद्रवेणमष्टयङ्कञ्चालोकमगण्यग्रस्ततो मे भद्रमाभूत् उपेति अस्यति अस्कन्धाय अस्कन्नं हि तत् यत् बर्हिषि स्कन्दति असो इति बर्हिषदमिति बर्हिषदं येव येनं करोति पराङ् येति वर्तते अध्वर्युः पशोः संज्ञप्यमानादिति संज्ञप्यमानात् पशुभ्य इति पशुभ्यः एव तत् नीतिन्हुते आत्मनः अनाव्रस्कायेत्यनाव्रस्काय गच्छति श्रियं प्रेति पशून् आप्नोति यः एवं वेद पश्चाल्लोकेति पश्चात् लोका वै एषा प्राची उदानीयत इत्यतो आनीयते यत् पत्नी नमः ते आतानेत्या आताना इति आह आदित्यस्य वै रश्मयः आताना इत्या आतानाः तेभ्यः एव नमः करोति अनर्वा प्रेति इति आह भ्रातृव्यः वै अर्वा भ्रातृव्यापनोत्या इति भ्रातृव्या अपनोत्यै घृतस्य कुल्याम् अन्विति सः प्रजयेति प्राजया सः राजः पोषेण इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते आपः देवीः शुद्धा युव इति शुद्धा युवः इति आह यथा यजुरिति यथा यजुः एव एतत् पशोः वै आलब्धस्येत्यालब्धस्य प्राणानिति प्राणान् सुगृच्छति वाक् ते येति प्यायताम् प्राण इति प्राणः ते येति प्यायताम् इति आह प्राणेभ्य इति प्राणेभ्यः एव अस्यासुजं समयति सा प्राणेभ्य इति प्राणेभ्यः अधीति पृथिवीं सुगुप्रेति विशति सा
अहोभ्यामित्यहः भ्याम् इति नीति नयति अहोरात्राभ्यामित्यहः रात्राभ्याम् एव पृथिव्यै शुचं समयति ओषधे त्रायस्व एनं स्वधित इति स्वाधिते मा एनं हिगंसिः इति आह वज्रः वै स्वधितिरिति स्वाधितिः शान्तिः पार्श्वतः एति छति मध्यतः हि मनुष्याः आच्छन्तीत्या आच्छन्ति तिरश्चीनं येति छति अनुचीनं हि मनुष्याः आच्छन्तीत्या आच्छन्ति यावर्त्या इति वि आवर्त्यै रक्षसां भागः असि इति सविमतः बर्हिः अक्त्वा अवेति अस्यति अस्मा एव रक्षागुंसि निरवदयत इति निः अवदयते इदम् अहं रक्षः अधमं तमः नयामि यः अस्मान् द्वेष्टि यं च वयं द्विष्मः इति आह द्वौ वा पुरुषौ यं च एव द्वेष्टि यः च एनं द्वेष्टि तौ उभौ अधमं तमः नयति इषे त्वा इति वपाम् उदिति खिदति इच्छते इव हि एषः यः यजते यद् उपतृञ्जादित्युपतृञ्जात् रुद्रः अस्य पशून् घातुकः स्यात् यद् न उपतृञ्जादित्युपतृञ्जात् अयथा स्यात् अन्यया उपतृणत्तीत्युपतृणत्ति अन्यया न धृत्यै घटेन द्यावा पृथिवी इति द्यावा पृथिवी प्रेति ऊर्ध्वाधाम् इति आह द्यावा पृथिवी इति द्यावा पृथिवी एव रसेन अनक्ति अच्छिन्नः प्रायः सुवीर इति सुवीरः इति आह यथा यजुरिति यथा यजुः एव एतत् क्रूरम् इव वै एतत् करोति यत् वपाम् उत्खिदतीत्युतो खिदति उरु अन्तरिक्षम् अन्विति इति आह शान्त्यै प्रेति वै एषः अस्मात् लोकात् चवते यः वशं मृत्यवे नीयमानम् अन्वारभत इत्यनु आरभते वपाश्रवणी इति वपाश्रवणी पुनः अन्वारभत इत्यनु आरभते अस्मिन् एव लोके प्रतीति तिष्ठति अग्निना पुरस्तात् एति रक्षसा अपहत्या इत्यपहत्यै अथो इति देवताः एव हव्येन अन्विति एति न अन्तमम् अङ्गारम् अतीति हरेत् यत् अन्तमम् अङ्गारम् अतिहरेदित्यति हरेत् देवताः अतीति मन्येत वायो इति वीति इहि स्तोकानाम् इति आह तस्मात् विभक्ता इति विभक्ताः स्तोकाः अवेति वज्यन्ते अग्रं वै एतत् पशूनां यत् वपा अग्रम् ओषधीनां बर्हिः अग्रेण एव अग्रं समिति अर्थयति अथो इति ओषधीषु एव पशून् प्रतीति स्थापयति स्वाहाकृतिभ्य इति स्वाहाकृतिभ्यः प्रेति इष्या इति आह यज्ञस्य समिष्ट्या इति संइष्यै प्राणापानामिति प्राणा अपानौ वै एतौ पशूनां यत् पृषदाज्यमिति पृषत् आज्यम् आत्मा वपा पृषदाज्यमिति पृषत् आज्यम् अभिघार्येत्यभिघार्य वपाम् अभीति घारयति आत्मन् एव पशूनां प्राणापानामिति प्राणा अपानौ दधाति स्वाहा ऊर्ध्वनभसमित्यूर्ध्वनभसं मारुतं गच्छतम् इति आह ऊर्ध्वनभा इत्यूर्ध्वनभाः अस्म वै मारुतः देवानां
वपाश्रपणी इति वपाश्रपणी प्रेति हरति तेन एव इति प्रेति हरति विशोचि इति प्रेति हरति तस्मात् विश्वञ्चौ प्राणापानाविति प्राणा अपानौ रोचनो रोचमानः शोभमानः कल्याणः వంతురాలు ఈ అలమేల్ మంగ గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుకలదానికి కోరికే
वसन्ते नर्तुना देवाः वसवस्त्रवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहता यशसा बलम् हविरिन्द्रे वयो दधुः वर्षाभिरऋतुनादित्याः सोमे सप्तदशे स्तुतम् वैरूपेण विसोजसा हविरिन्द्रे वयो दधुः शारदेन ऋतुना देवाः एकविकंसर्भवस्तुतम् वैराजेन श्रिया श्रियम् हविरिन्द्रे वयो दधुः हेमन्तेन ऋतुना देवाः मरुततृणवे स्तुतम् बलेन शक्वरी सहः हविरिन्द्रे वयो दधुः शैशिरेण ऋतुना देवाः त्रयस्त्रिगुंसे स्तुतम् सत्येन रेवती क्षत्रम् हविर्यो दधुः यो दीक्षामदिरे जयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा ेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా అడబాలసతి బోనమారగించు మటంచు బడిబడిని కడు విన్నపము సేయగా అడబాలసతి బోనమారగించు మటంచు బడిబడిని కడు విన్నపము సేయగా పుడుగని పరాకుతో నుండి నెచ్చలి మీద పుడుగని పరాకుతో నుండి నెచ్చలి మీద బడలి పొరగినది నీ పాదంబులానా వనిత భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా
వీడేమవతరింపుమటంచు అడరి కప్పురపు పలుకందియగా అడపంబు సతి వీడేమవతరింపుమటంచు అడరి కప్పురపు పలుకందియగా కడకంట చూడదిదే కాతాళము మరపో కడకంట చూడదిదే కాతాళము మరపో పడతి ఇప్పుడు నీ పాదంబులానా ఆ
सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।